ओम श्री गुरुभ्यो नमः। हरिः ओम। प्राणो रक्षति विश्वमेजत यर्यो भूत्वा बहुधा बहुने सगत्सर्वं व्यानश यो देवो देवेश विभूरन्तः आवृदूदात् क्षेत्रगद्धगद्वृषा तमित्प्राणं मनसोपशिक्षत अग्रं देवानामिदमुत्तनो हविः मनसश्चित्तेदं भूतं भव्यं च गुप्यते तद्धि देवेष्वग्र्यम् आन एतपुरश्चरत् सह देवैर्मगुंहमं मनश्रेयसि श्रेयसे कर्मणि यज्ञपतिन्धुदत जुषदां मे वागिदगुं हविः विराट् देवी पुरोहिता अव्यवाडनपायिनी निजारूपाणि बहुधा वदन्ते पेशागुंसि देवाः परमे जनित्रे सा न विराडनपस्फुरन्ति वाग्देवी जुषदामिदगुं हविः चक्षुर्देवानां ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमशेमः मानो आसीद्विचक्षणम् आयुर्नः प्रतेर्यदाम् अनन्धाश्चक्षुषा वयं जीवा ज्योतिरशेमः सुवर्ज्योतिरदामृतम् श्रोत्रेण भद्रमुदशन्वन्ति सत्यं श्रोत्रेण वाचं बहुधोद्यमाना श्रोत्रेण मोदश्च महश्च श्रोगत श्रोत्रेण सर्वादिश आशनोमे येन प्राच्या उत दक्षिणा प्रतीचेदिश शृण्वन्त्युत्तरात् तदिच्छ्रोत्रं बहुधोद्यमानम् अरान्ननेमिः परिसर्वं बभूव उदेहि वाजिन्या अस्यप्सन्तः इदगुं राष्ट्रमाविशसूनृतावत् यो रोहितो विश्वमिदं दजाना स नो राष्ट्रे सुधितान् दधातु रोहगं रोहित आरुरोह प्रजाभिर्वृद्धिं जनिषामुपस्थं ताभिः सगं रब्धो अविदच्छडुर्वेः गातुं प्रपश्यन्यः राष्ट्रमाह आहारिषेद्राष्ट्रमिह रोहितः मृधो व्यास्तद्भगन्नो अस्त अस्मभ्यं वा पृथिवी शक्मरेभिः राष्ट्रं दुहासामिह रेवतेभिः विममर्षरोहितो विश्वरूपः समाजः क्राणः प्ररुहरुहश्च दिवङ्गत्तादमहता महिम्ना विनो राष्ट्रमणक्तपगसा स्वेन दास्ते विशस्तपसा सम्बभूवः गागत्रं वत्समनुतास्त आगुः तास्ताविशन्तमहसा स्वेन सम्माता पुत्रो अभ्येतुरोहितः योजमुग्रामरुतः पुष्णिमादरः इन्द्रेण सगुजा प्रवणेच्छ शत्रून् आवो रोहितो अशनोदभिद्यवः त्रिसप्तासो मरुतस्वादु संवदः रोहितो द्यावा पृथिवी जजान तस्मिग्गस्तन्तुं परमेष्ठीददान तस्मिन् छिश्रिगे अज एकपाद अदृगं हद्यावा पृथिवी बलेन रोहितो द्यावा पृथिवी अदृगं हद तेन सुवस्तभितन्तेन नाकः सो अन्तरिक्षे रजसो विमानः तेन देवास्य वरन्मविन्दन् शुषेवन्ता भानवो दीदिवागुं समग्रासो जुह्वो जातवेदः उक्षन्तित्तावाजिनमाघृतेन सगुं समग्ने जपसे भोजनानि अग्ने शब्दमहते सौभगाय तवद्युम्नान्युत्तमानि सन्तो सञ्जास्पत्यगुं सिगममाकुनश्व शत्रुगतामभितिष्ठा महागुंसि पुनर्नगिन्द्रो मघवा ददातु धनानि शक्रो धन्यस्य राधा आह अर्वाचीनं गृणदां याचितो मनः सृष्टिनो अस्य हविषो जुषानः यानि नो जिनन्धनानि जहर्थशूरमन्युना इन्द्राणविन्दनस्ताने अनेन हविषा पुनः इन्द्र आशाभ्यः परे सर्वाभ्यो भजङ्करद जेता शत्रोन् विजर्षणिः आकूत्यैत्ता कामागित्ता समृद्धेत्ता पुरोदधे अमृतत्तागि जीवसे आकूतिमस्यावसे काममस्य समृद्धि इन्द्रस्य युञ्जते ध्वजः आकूतिं देवीं मनसः पुरोदधे यज्ञस्य माता सुहवा मे अस्थो यदिच्छामि मनसा स कामः विदेगमेन धृतगेन विष्टं स्येदग्निरग्ने गुम्रत्तेऽत्यन्यान् यत्र वाजीतनजो वीडुपाणिः सहस्रपाछा अक्षरा समेते आशानान्ताशापालेभ्यः चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यः विधेम हविषा वयं विश्वा आशामधुना सगं सृजामि अनमीवा आप औषधिगो भवन्तो अयं यजमानो मृधो व्यस्यताम् अग्रभीताः पशवः सन्तु सर्वे अग्निः सोमो वरुणो मित्रगिन्द्रः बृहस्पतिः सविता सहस्री पूषा नो गोभिरवसा सरस्वती तष्टारूपाणि समनक्तु यज्ञैः तष्टारूपाणि दधते सरस्वती पूषा भगगुं सविता न ददातु बृहस्पतिर्ददिन्द्रः सहस्रं मित्रो दाता वरुणः सोमो अग्निः आनो भर भगमिन्द्रद्युमन्तं नितेदेष्णस्य धीमहि प्ररेके उर्व इव पप्रथे कामो अस्मे
तमाप्रणा वसुपते वसूनाम् इमं कामं मन्दजागोभिरश्वैः चन्द्रवता राधसा पप्रथश्च सुवर्जवो मतिभिस्तुभ्यं विप्राः इन्द्राजवाहः कुशिकासो अक्रन्न इन्द्रस्य न वीर्यानि प्रवोचं यानि चकार प्रथमानि वज्रे अहन्न हिमन्वपस्तदर्ध प्रवक्षना अभिनत्पर्वतानाम् अहन्न हिं पर्वतेषु श्रीगानं तष्टा आस्मै वज्रग्रः स्वर्गन्धदक्ष वाश्र इव धेन वस्यन्दमानाः अञ्जः समुद्रमवजग्मुरापः वृषाजमानोऽवनीत सोमं त्रिकत्रिकेष्वविवत्सुतस्य आसायकं मखपादत्तवज्रम् अहन्नेनं प्रथमजामहीनाम् यदिन्द्राहन् प्रथमजामहीनाम् आन्माजिनाममिनाः प्रोतमादाः आत्सूर्यञ्जनगन्ध्यामुषासं तादीक्नाशत्रोन्न किला विवित्से अहन् वृत्रं वृत्रधरं व्यगुंसम् इन्द्रो वज्रेण महता वधेन स्कन्धागुंसि वकुलिशेना विवृक्ना अहिश्रगत उपपक्पृथिव्या अजोध्यव दुर्मद आहि जुह्वे महावीरन्त विबाधमर्जीशं नातारीरस्य समृतिं वधानां सगुमृजानाः पिबिष इन्द्रशत्रुः विश्वो विहाजा अरदेः वसुर्दधे हस्ते दक्षिणे तरणिर्नशिश्रथद श्रवस्सगा नशिश्रथद विश्वस्मा इति शुध्यसे देवत्र हव्यमोहिषे विश्वस्मा इत्सुकृते वारमर्न्वते अग्निर्द्वाराव्यर्न्वते उदुज्जिहान अभिकाममेरगन् प्रपञ्चन् विश्वा भुवनानि पूर्वथा आकेतुनाशिषमिद्धो गजिष्ठः कामन्नो अग्ने अभ्यर्य दिग्भ्यः जुषानो बर्हिर्हमृतेषु दूढ्यः जुषानो हव्यममृतेषु दूढ्यः आनरयिं बहुलाङ्गोमतीमिषं निधेयक्ष्मदमृतेषु भूषन् अश्विन् निधेयक्षदमृतेषु भूषन् अश्विना यज्ञमागतं दाशुषः पुरदगुंससा पूषा रक्षतु न रयिम् इमं यज्ञमश्विना वर्धयन्ता इमो रयिं यजमानागधत्तम् इमौ पशून् रक्षतां विश्वतो नः पूषा नः पातु सदमप्रगच्छन् प्रते महे सरस्वते सुभगे वाजिनीवते सत्यवाचे भरे मतिम् इदन्ते हव्यं घृतवत् सरस्वते सत्यवाचे प्रभरे मा हवे गुंशे इमानि ते दुरिता सौभगानि तेभिर्वजगुं सुभगा सस्याम यज्ञो राजो यज्ञ एषे वसूनां यज्ञः सस्यानामुतसुक्षितीनां यज्ञ इष्टः पूर्वचित्तिं दधातु यज्ञो ब्रह्मन् वागुम् अप्येतु देवान् अयं यज्ञो वर्धदाङ्गोभिरश्वैः यं वेदिः सपत्या सुवीरा इदं बरेहरति बरेः गश्यन्या इमं यज्ञं विश्वे अवन्तु देवाः भग एव भगवागुमस्तु देवाः तेन वदं भगवन्तस्याम तन्ता भग सर्वगिज्जो हवेमे सना भगपुर एता भवेह भगप्रणेतर भग सत्यराधः भगेमान्दिगमदवदन्नः भगप्रणो जनजगोभिरश्वैः भगप्रणभन्भवन्तस्याम शश्वते समा अपगन्ति लोकाः शश्वते समा अपगन्त्यापः इष्टं पूर्तुकं शश्वती नागुं समानागुं शाश्वतेन अभिषेष्टानन्दं लोकं परमारुरोह यमेव साजा प्रथमा व्योच्छद सा देव्यः कुर्वते पंच यमेव साजा प्रथमा व्योच्छद साधु सा रूपाणि कुरुते पंचदेवी दे स्वसारो वगतस्तन्त्रमेतद सनातनं विददकुं षण्मजोकम् अवान्यागस्तन्तो ओन्किरतो धत्तो अन्यान् नावप्रज्ञाते नगमाते अन्तम् आवागन्तोदवाहासो अद्य वृष्टिये विश्वे मरुतो जनन्ते अय्यो अग्निर्मरुतः समिद्धः एतन्दुषद्धं कवचो जुवानः धारावरा मरुतो धृष्णुवोजसः मृगान भीमास्तभिषेभिरोर्मिभिः अग्नजो न शिशुचा नारजेशिनः भ्रमिन्धमन्त उपका अवृण्वत विचक्रमेऽत्र देवः आवेधसन्नीलपृष्ठं बृहन्तं बृहस्पतिकं सदने साधगद्धं सातद्यो निन्दम आदे दिवागुंसं हिरण्यवर्णमरुषकुं सपेम सहि शुचिः शतपत्रस्य शुन्ध्युः हिरण्यवाशीरिशिरस्य वर्षाः बृहस्पतिः सस्वावेशरिश्वाः पूरुसकेभ्य आशुतिङ्करिष्ठः पूषग्स्तवव्रते वयं नरिष्येम कदाचन स्तोतारस्त इहस्मसे यास्ते पूषन्नाव अन्तः समुद्रे हिरण्यजेरन्तरिक्षे चरन्ते याभिर्जासु दूत्यागुं सूर्यस्य कामेन कृतश्रव इच्छमानः अरण्यान्यरण्यान्यसौ या प्रेव नश्यसे कथाग्रामन्न पृच्छसे नक्ताभीरिव विन्दति वृषारवाजवदते यदुपावचिचिच्चिकः आघाटेभिरिव धावगन् अरण्यानिर्महीयते उत गाव इवादन्
उतो वेश्मेव दृश्यते उतो अरण्यानि साजं शकटीरिवसर्जते गामङ्गैष आह्वयते दार्वङ्गैष उपावधीत प्रसन्नरण्यान्यागुं साजम् अकृक्षदिति मन्यते न वा अरण्यानिर्हन्ते अन्यश्चेन्नाभिगच्छते स्वादोः फलस्य दग्धा यत्र कामन्निपद्यते आञ्जनगन्धे गुंसुरभीं बह्वन्नाम कृषीवलां प्राहं मृगाणां मातरम् अरण्यानीमशगुंसिषं वार्त्रहत्यागिशवसे प्रतनासाह्याग च इन्द्रत्तावृत्तगामसे सुब्रह्माणं वीरवन्तं बृहन्तं उरुङ्गभीरं प्रथमुद्रमिन्द्र श्रुतऋषिमुग्रमभिमातिशाहम् अस्मभ्यं चित्रं वृषनगं रगिन्धा आह क्षेत्रिगैत्ता निर्वृत्यैत्ता द्रुहोमुञ्चामि वरुणस्य पाशात् अनागसंब्रह्मणेत्ताकर द्रुहोमुञ्चामि वरुणस्य पाशात् अनागसंब्रह्मणेत्ता करोमि शिवे ते द्यावा पृथिवी उभे इमे वार्त्रहत्यागिशवसे प्रतनासाह्यागि च इन्द्रत्तावर्तगामसे सुब्रह्माणं वीरवन्तं बृहन्तं उरङ्गभीरं प्रथमुद्रमिन्द्र उरङ्गभीरं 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 प्रथभुत्नमिन्द्र शुतऋषमुग्रमभिमातिशाहम् अस्मभ्यं चित्रं वृषनगं रगिन्धा आह क्षेत्रिगैत्ता निर्वृत्यैत्ता द्रुहोमुञ्चामि वरुणस्य पाशात् अनागसंब्रह्मणेत्ता करोमि शिवे ते द्यावा पृथिवी उभे इमे शन्ते अग्निः सहाद्भिरस्तु शन्द्यावा पृथिवी स औषधीभिः शमन्तरिक्षगुं सह वातेन ते या देवीश्चतस्रः सन्ते चतस्रः प्रदिशो भवन्तो या देवीश्चतस्रः प्रदिशः वातपत्नीरभिसूर्यो विचष्टे तासा आन्ता जरस आदधामे प्रजक्ष्म एतु निर्वृत्तिं वराचयेः अमोच यक्ष्मा आद्दुरितादवर्ति दुहः पाशान्निर्वृत्ति चोदमोचे अह अवर्तिमविदत्स्योनम् अप्यभूत् भद्रे सुकृतस्य लोके सूर्यमृतन्तमसोग्राह्यागद देवा अमुञ्चन्न सृजन्वेन सह एवमहमिमङ्क्षे त्रिगाज्यामि शंसात् द्रुहोमुञ्चामि वरुणस्य पाशात् बृहस्पते युवमिन्द्रश्च वस्वः दिव्यस्येषाचे उत पार्थिवस्य धत्तगुं रजग्स्तुवते कीरगेचित् यूजं पात स्वस्तुभिः सदा नः देवायुधमिन्द्रमाजोहुवानाः विश्वावृधमभिये रक्षमाणाः येन हता दीर्घमध्वानमायन्न अनन्तमर्थमनिवर्ध्यमानाः यत्ते सुजाते हिमवत्सुभेषुजं मजो भूष्यन्तमायद्धृतोऽसि ततो नो देहि सीबले अदो गिरिभ्यो अधिगत् प्रधावसे सुखं शोभमाना कन्येव शुभ्रे तान्तामुद्गला हविषा वर्धगन्ते सा न सीबले रगिमा भाजजेह पूर्वं देव अपरेणानुपश्यन् जन्मभिः जन्मान्यवरैः पराणि वेदानि देव अजमस्मीति माम् अहगुं हित्ता शरीरं जरसः परस्तात् आभूतिं भूतिं वजमश्न्य प्राणापानौ चक्षुश्रोत्रं वाचं मनसि संभृतां हित्ता शरीरं जरसः पुरस्तात् आभूतिं भूतिं वजमश्न्यवामहे इमा एवता उषसोजाः प्रथमा व्यौच्छन्न सा देव्यः कुर्वते पञ्चरूपा शश्वतेर्नावभ्रज्यन्ते न गमन्त्यन्तं वसूनान्ताधीतेन रुद्राणां मूर्म्या आदित्यानां तेजसा विश्वेशां देवानां कर्तना मरुतामेम्ना जुहोमि स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आश्वासासु दुःशहः इदं वर्चो अग्निना दत्तमागाद यशोभर्गस्सह ओजोबलं च दीर्घागित्तागशतशारदाग प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वाजुरसि सर्वाजुरसि सर्वमाजुरसि सर्वम् आजुर्भूयात् सर्वमाजुर्गेशं भवस्वः अग्निर्धर्मेणान्नादः मृत्युर्धर्मेणान्नपतिः ब्रह्मक्षत्रज्ञस्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुर एता यमः पञ्चाः चन्द्रमाः पुनरसस्वाहा अग्निरन्नादोन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः वरुणः क्षत्रं क्षत्रपतिः वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रं क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलं बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा
बृहस्पतिर्ब्रह्म ब्रह्मपदे ब्रह्मास्मिन् यज्ञे यजमानाय ददातु सविता राष्ट्रकं राष्ट्रपदे राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा पूषा विशां वित्पदे यजमानाय ददातु सरस्वती पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा तष्टापशूनां मिथुनानागं रोपकृद्रोपपदे रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा सगे ऐं पाहि यरजेषेतरुत्रः यस्य प्रभान् वृषभोजो मतीनां योगोऽत्र भृद्वज्रभृद्यो हरिष्ठाः सगेन्द्रचित्रागम् अभिदृन्धि वाजान् आते शुष्मा वृषभ एत पश्चात् ओत्तरादधरागा पुरस्ताद् आविश्यत अभिसमे एत्तर्वाङ् इन्द्रद्युम्नकं सवर्वध्ये ह्यस्मे प्रोष्पस्मे पुरोरथम् इन्द्रायिषु समर्चत अभीके जिदुलोककृत संगे समत्सवृत्रः अस्माकं बोधितो दिदा नभन्तामन्यकेशान् ज्याका अधिधन्वस इन्द्रं वजकुं शुनासीरम् अस्मिन् यज्ञे हवामहे आबाजेर्वनागमद इन्द्रायिषुनासीराजा श्रुताजुहदनो हविः ऋषतां प्रतिमेधिरः प्रहव्यानि घृतवन्त्यस्मै अर्यश्वाज भरता सुजोषा आह इन्द्रार्थभिर्ब्रह्मणा वावृधानः शुनासीरी हविरदुञ्जुषस्व वगस्व वर्णा उपसेदुरिन्द्रं प्रजमेधार्षिको नाधमानाः अबद्धान्तमोर्निः पोर्धिचक्षुः मुग्धस्मान्निधगेव बद्धान् बृहदिन्द्राजगायत मरुतो वृत्रहन्तमं येन ज्योतिरजनगन्धता वृधः देवं देवागिजागृवे काम्यहैकाः कयमे पतङ्गाः मान्थालाः कुलिपरिमापतन्ते अनावृतेनान् प्रथमन्तु देवाः सौपर्णं चक्षुस्तनुवा विदेज एवावन्दस्य वर्णं बृहन्तं नमस्याधीरममृतस्य गोपान् स नः शर्म त्रिवरोथं विजगुंसद यूजं पात स्वस्तिभिः सदा नः नाके सुपर्णमुपगत्पतन्तं सदा वेणन्तो अभ्यचक्षतत्ता हिरण्यपक्षं वरुणस्य दूतं यमस्य योनौ शकनं भरण्यं शन्नो देवीरभिट्टये आपो भवन्तु पीतगे शय्यारभिस्रवन्तु नः ईशानावार्याणां क्षयन्तेश्चर्षणीनाम् अपोजा चामि भेषजम् अप्सिमे सोमो अब्रवीत् अन्तर्विश्वानि भेषजा अग्निञ्च विश्वशम्भुवम् आपश्च विश्वभेषजेः यदप्सुते सरस्वते गोष्वश्वेषिगन्मधो तेन मे वाजिनीवते मुखमन्धि सरस्वती या सरस्वती वैशम्भल्या तस्यां मे रास्व तस्या आस्ते भक्षीय तस्या आस्ते भोगिष्ठभाजो भोगास्म अहं तदस्मि मदसि त्वमेतद ममासि योनिस्तव योनिरस्मै ममैव सन्वः हव्यान्यग्ने पुत्रः पितृलोककृज्जातवेदः यहैव सन्तत्र सन्तन्ताग्ने प्राणेन वाचा मनसा बिभर्मे तिरोमा सन्तमायुर्मा प्रहासीद ज्योतिषात्ता वैश्वानरेणोपतिष्ठे अगन्ते योनिर्ऋत्विगः यतो जातो अरोतथाः तञ्जानन्नग्न आरोह अथा न वर्धजार्जिम् जाते अग्ने जग्निजातनोस्तये ह्यारोहात्मात्मानम् अच्छावसो निकर्मन्नस्मे नद्या पुरोणे यज्ञो भूत्वा यज्ञमासीद स्वाञ्योनिम् जातवेदो भुव आजाजमानस्य क्षय एहे उपावरोह जातवेदः पुनस्तं देवेभ्यो हव्यं वहनः प्रजानन् आजः प्रजागं मृगमस्मासु देः अजस्रो दीदिहिनो दुरोणे तमिन्द्रं जोहवीमि मघवानमुग्रं सत्रा दधा नमप्रतिष्ठितकुं शवाकुंसे मगुम्हिष्टो गीर्भिराजयज्ञोपवर्तत राजेण विश्वासपथाकनाथ वज्री त्रिकदृगेषु महिषो जवाशिरन्तु विशुष्मस्त्रिवद सोममपि बद्विष्णुना सुतं यथा वसद सगे एं ममादमहि कर्म कर्तवे महामुरुं सेनकुं षष्ठदेवं देवः सप्तमिन्दुकुं सप्तगिन्द्रः विदद्यते सरमारुग्रमद्रेः महिपाचः पूर्वकं सध्रियकः अग्रन्यगच्छपद्यक्षराणाम् अच्छारवं प्रथमा जानति गा आद विदद्गव्यगुं सरमादृढमूर्वं ये नानुकं मानुषी भोजते विड आये विश्वा आश्वपत्यानि चक्रः कृत्नानास अमृतत्तादगादं तन्नभन्नपदे देवहूतौ भूरे निभृत्ता हर्यश्वः गुंसे तन्निदस्सुञ्चिमुरिं धिनिञ्चास्वापयोदभीतजे स्वहन्तो एवापाहि प्रत्नथा मन्दतत्वा शुद्धिब्रह्मवावृधः सोतगीर्भिः आविसूर्यं कृणेः पीपिहीशः जहि शत्रोगुं रभिगा इन्द्रतन्धे अग्ने बाधस्व विमृधो नदस्स अपामी वा अपरक्षाकुं सिसेध अस्मात् समुद्रात् बृहतो दिवो नः
अपां भूमानमुपनसृजयः यज्ञप्रतिष्ठिसुमतौ शुषेवा आत्ता वसो निपुरिधा विशन्तो दीर्घमायुर्गजमानाय कृण्वन् अथामृतेन चरितारमङ्घे इन्द्रश्नुनावद्वितनातिशीरं संवत्सरस्य प्रतिमानमेतद अर्कः सज्जोतिस्तदसा सज्ज्येष्ठं संवत्सरकं शुनवत्सीरमेतद तदर्क तद शुनवत्सीरमेतद तदर्करो इन्द्रस्य प्रगतं पुरुत्मना इन्द्रस्य प्रगतं पुरुत्मना तदर्करोपं विमानमेते द्वादशारे प्रतिष्ठते दृशा अश्वायन्तो गव्यन्तो वाजगन्तः हवामहे तोपगन्तवा ओ आभूषन्तस्तासु मतौ न वाजा पगमिन्द्रत्ता शुनगुं हुवेम प्राणशुनगुं हुवेम हरिः ओम्।